कृष्ण कृष्ण महायोगीं स्त्वमाद्य पुरुष पराः व्यक्ता व्यक्तमिदं विश्वं रूपं ते ब्राह्मणा विदुः त्वमेक सर्वभूतानां देहास्वात्मेन्द्रियेश्वराः त्वमेव कालो भगवान् विष्णुरव्यय ईश्वराः त्वं महान् प्रकृति सूक्ष्मा रज सत्व तमोमयी त्वमेव पुरुषोऽध्यक्षः सर्वक्षेत्र विकारवीत् गुह्यमाणैस्त्वमग्राह्यो विकारै प्राकृतैर्गुणैः कोन् विहार्हति विज्ञातुं प्राक्सिद्धं गुणसंवृताः तस्मै तुभ्यं भगवते वासुदेवाय वेधसे आत्मद्योतगुणैश्चन्ना महिम्ने ब्रह्मणे नमः यस्यावतारा ज्ञायन्ते शरीरेष्व शरीरिणाः तैस्तैर्तुल्यातिशयैर्वीर्यैर्देहिष्वसङ्गतैः स भवान् सर्वलोकस्य भवाय विभवाय च अवतीर्णोऽंशभागेन साम्प्रतं पतिराशिषां नमः परमकल्याण नमः परममङ्गल वासुदेवाय शान्ताय यदूनां पतये नमः अनुजानीहि नौ भूमांस तवानुचर किंकरौ दर्शनं नौ भगवत ऋषेर आसीद अनुग्रहात् वाणी गुणानुकथने श्रवणौ कथायां हस्तौ च कर्मसु मनस्तव पादयोर्नाः स्मृत्यां शिरस्तव निवास जगत् प्रणामे दृष्टि सतां दर्शनेस्तु भवत्तनूनाम्।